में आपका स्वागत है। आज का रुद्राभिषेक का कार्यक्रम प्रारंभ होने जा रहा है। आप लोग ध्यान से श्रवण करें और देखें। बाबा दुखहरेश्वर आप सभी का दुख हर लेंगे। हर हर महादेव। ओम नमस्ते गणपतये। तमेव प्रत्यक्षं तत्त्वमसि, तमेव केवलं कर्तासि, तमेव केवलं धर्तासि, तमेव केवलं हर्तासि, तमेव सर्वं खलविदं ब्रह्मासि। त्वं साक्षादात्मासि नित्यं मृतं वच्मि सत्यं वच्मि। अवत्वं माम् अववक्तारम् अवश्रोतारम् अवदातारम् अवधातारम् अवानुजाम् अवशिष्याम् अवपश्चाताय अवपुरस्तात् अवोत्तराताय अवदक्षिणाताय अवचूर्ध्वाताय अवाधराताय सर्वतो मां पाहि पाहि समन्तात्। त्वं वाङ्मयस्त्वं चिन्मयः त्वमानन्दमयस्त्वं ब्रह्ममयः त्वं सच्चिदानन्दाद्वितीयोऽसि। त्वं प्रत्यक्षं ब्रह्मासि, त्वं ज्ञानमयो विज्ञानमयोऽसि। सर्वं जगदिदं तत्त्वो जायते, सर्वं जगदिदं तत्त्वतिष्ठति, सर्वं जगदिदं तैलमीष्यते, सर्वं जगदिदं तैपत्येते। त्वं भूमिनापोर्णो नमः, त्वं चत्वारि वाक्पदानि, त्वं गुणत्रयातीतः, त्वं देहत्रयातीतः, त्वं कालत्रयातीतः, त्वं मूलाधारस्थितोऽसि नित्यं, त्वं सत्त्रयात्मकः, त्वं योगिनो ध्यायन्ते नित्यं, त्वं ब्रह्मा त्वं विष्णुः त्वं रुद्रः त्वं इन्द्रः त्वम् अग्निः त्वं वायुस्त्वं सूर्यस्त्वं चन्द्रमास्त्वं ब्रह्म भूर्भुवः स्वरों गणादीन् पूर्वमुच्चार्य वर्णादीस्तदनन्तरम् अनुस्वारफलकरः अर्धेन्दुलसितं दारेण रुद्धम् एतत्त्वमनुस्वरूपं ककारपूर्वरूपम् अकारो मध्यमरूपम् अनुस्वारस्यान्तरूपम् बिन्दुरुत्तररूपम् नादस्पन्दनं संज्ञा सन्देशैषा गणेश चित्रगायत्री छन्दः श्रीमहागणपतिर्देवता। ॐ गणपतये नमः। एकदन्ताय विद्महे वक्रतुण्डाय धीमहि तन्नो दन्तिः प्रचोदयात्। एकदन्तं चतुरहस्तं पाशुं कुलधारणं मृदं च संहस्ते बिभ्राणं मुसलध्वजं रक्तं लम्बोदरं शूलाकर्णकं रक्तवासं रक्तगन्धानुलिप्ताङ्गं रक्तपुष्पैः सपूजितं भक्त्यानुकम्पिनं देवं जगत्कारणमच्युतम्। आविर्भूतो च शिष्टादो प्रकृते पुरुषात्परम् एवं ध्यायति यो नित्यं स योगी योगिनां वरः। नमो भ्रातपतये नमो गणपतये नमः प्रमदपतये नमस्ते लम्बोदराय एकदन्ताय विनाशने शिवसुताय श्रीवरदमूर्तये नमः। ॐ शान्ति शान्ति शान्तिः। मङ्गलं भगवान् विष्णु मङ्गलं गरुडध्वजा मङ्गलं पुण्डरीकाक्ष मङ्गलाय तनो हरिः। विष्णवे नमः विष्णवे नमः विष्णवे नमः। आचमनम् ॐ केशवाय स्वाहा, ॐ नारायणाय स्वाहा, ॐ माधवाय स्वाहा। हस्तो प्रक्षालनं गोविन्दाय नमो नमः। प्राणायामः प्रणवस्य परब्रह्म श्रीदेवी गायत्री छन्दः परमात्मा देवता प्राणायामे विनियोगः। ॐ इदं विष्णुरवीतकरामे दरे धानि दधे पादं मा समूढमश्यपागुं सुरे स्वाहा। आपोज्योतिषोऽमृतं ब्रह्मभूरभुवस्वरो महस्तौ प्रक्षालनम्। अथ दीपपूजनम्। ॐ अग्निर्ज्योतिघा ज्योतिर्मान्यर्गुमो वर्चसा वर्चसवान्ना सहस्रादा आसे सहस्रायतवा भूदीपदैवरूपस्त्वं कर्मसाक्षेण विघ्नकरे यावत् कर्म समाप्तिः स्यात् तावत् त्वं सुस्थिरो भव। कर्मसाक्षिणे नमः। दीपाधाराय नमः। हस्तौ प्रक्षालनम्। पवित्रीकरणम्। ॐ अपवित्रः पवित्रो वा सर्वावस्थां गतोऽपि वा यस्मरेत् पुण्डरीकाक्षः सर्वायाभ्यन्तरासुचि पुण्डरीकाक्षः पुनातो पुण्डरीकाक्षः पुनातो पुण्डरीकाक्षः पुनातो। पृथिवीति मन्त्रस्य मेरो पृष्ठसे सुरां छन्दः कुर्मो देवता आसने विनियोगः। पृथिवी त्वया दत्ता लोका देवेत्तं विष्णुना दत्ता त्वं च धारे मां देवी पवित्रं गुरुशासनं। ऊर्ध्वके शिवरूपाक्षे मानसोडितभोजने तिष्ठते वन्दे ध्यानोपदेशं कुरु स्वमे। तीक्ष्णध्वंसमहाकाय कल्पान्तधनोपमा। महाभैरवाय नमस्तुभ्यं अनुग्रहं दातुमर्हसि। श्रीमद्भैरवाय नमः। गुरुर्ब्रह्मा गुरुर्विष्णु गुरुर्देवो महेश्वरः गुरुर्साक्षात् परब्रह्म तस्मै श्री गुरुवे नमः। अस्मत् श्री गुरुचरणकमलेभ्यो नमः। हस्ते गन्धाक्षतपुष्पाणि गृहीत्वा मङ्गलमन्त्राणि पठेयुः दियोः। शान्तिरान्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोषधयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि यतो यतः समीहसे ततो नो अभयं कुरु शन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः शान्तिर्भवतु। श्रीमन्महागणाधिपतये नमः। लक्ष्मीनारायणाभ्यां नमः। उमामहेश्वराभ्यां नमः। पाणिहिरण्यगर्भाभ्यां नमः। श्रीपुरन्दराभ्यां नमः। मातापितृभ्यो नमः। ईष्टदेवताभ्यो नमः। कुलदेवताभ्यो नमः। ग्रामदेवताभ्यो नमः। स्थानदेवताभ्यो नमः। वासुदेवताभ्यो नमः। सर्वेभ्यो देवेभ्यो नमः। सर्वेभ्यो ब्राह्मणेभ्यो नमः। सिद्धिबुद्धिसहिताय श्रीमन्महागणाधिपतये नमः। विश्वेकर्माधवं दण्डं दण्डपाणिं च भैरवां वन्दे काशीगुहां गङ्गा भवानी मणिकर्णिकां वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। विनायकं कुरु मानं ब्रह्म विष्णु महेश्वर सरस्वती प्रणम्यादौ सर्वकामार्थसिद्धये। सिद्धिबुद्धिसहिताय श्रीमन्महागणाधिपतये नमः। सङ्कल्पः हस्ते अक्षतपुष्पं द्रव्यं दुर्वाङ्कुर जलमादाय हरि ओं विष्णवे नमः। विष्णवे नमः। विष्णवे नमः। विष्णुर्विष्णुर्विष्णुः श्रीमद्भगवतो महापुरुषस्य विष्णुराज्ञा प्रवर्तमानस्य अद्य श्रीब्राह्मणो वहिनीन्द्रियप्रारार्धे विष्णुपदे श्री श्वेतवाराहकल्पे वैवस्वतमनमन्तरे 28तमे युगे कलियुगे कलिप्रथम चरणे जम्बुद्वीपे भूर्लोके भारतवर्षे भरतखण्डे आर्यावर्ते गतेशान्तर्गता अविमुक्त वाराणसी क्षेत्रे आनन्दवने महाश्मशाने गौरीमुखे त्रिकण्टक विराजिते भागीरथ्याः उत्तरवाहिन्या पश्चिमे दिगभागे विक्रमसखे शुभस्थाने श्री दुःखरेश्वर मंदिर प्रांगणे दुःखरेश्वर महादेव सन्निधौ प्रमादिनाम्नि संवत्सरे मार्तण्ड सौम्यायने महामांगल्यप्रदमासोत्तमे मासे श्रावण मासे कृष्णपक्षे अद्य कृष्णपक्षे यथा नवम्यां परमणि शुभपुण्यतिथौ भौमवासराहितायां मंगलवासराहितायां शुभनक्षत्रे योगे करणे देवराजगुरौ शेषेषु ग्रहेषु विविधराशि स्थानानि स्थितेषु सत्सु एवं ग्रहगुणगण विशेषण विशिष्टायां शुभपुण्यतिथौ स्वगोत्रः स्वनामः यजमानस्य नाम गोत्रः काश्यपगोत्रोत्पन्नस्य अभिषेक श्रीवास्तव नामधेयस्य यजमानस्य काश्यपगोत्राय सृष्टिगुप्ता नामधेयस्य यजमानस्य काश्यपगोत्राय दयागुप्ता नामधेयस्य यजमानस्य पराशरगोत्रोत्पन्नस्य गजेन्द्र नारायण सिंह वर्मणे नाम यजमानस्य ध्येयस्य सपरिवारस्य यजमानस्य सपरिवारस्य सकुटुम्बस्य आत्मनः श्रुति स्मृति पुराणोक्ता वेदोक्ता शास्त्रोक्ता तंत्रोक्ता पुण्यफल प्राप्त्यर्थं कायिक वाचिक मानसिक सांसार्गिक सर्व पापक्षय पूर्वक नैरुज्य दीर्घायु बलपुष्टि धन धान्य समृद्ध्यर्थं धर्मयर्थ काम मोक्ष चतुर्विध पुरुषार्थ सिद्ध्यर्थं आधिदैविक आधिभौतिक आध्यात्मिक त्रिविधा तापोपशमन पूर्वक श्री सूर्यादि नवग्रह अनुकूलता सिद्ध्यर्थं। यजमानस्य मनोभीष्टकामना सिद्ध्यर्थं श्री दुःखहरेश्वर महादेव कृपा प्रसाद प्राप्त्यर्थं अद्य ब्राह्मणैः सह ब्राह्मणद्वारा न्यासध्यानपूर्वक श्री दुःखहरेश्वर महादेव पूजनपूर्वक दुग्धाम्बुधारयां रुद्राभिषेककर्माहं तदगत्वेन उत्तराङ्गपूजनपूर्वक आरार्तिक्यकर्मसङ्कल्पवयं करिष्यामः। तत्रादौ निर्विघ्नता सिद्ध्यर्थम् आदौ गणपति स्मरणम् अहं करिष्ये। ॐ जज्जागरतो दूरमुदैति दैवन्तदुसुतयतथैवैते दूरङ्गमञ्ज्योतिखाञ्ज्योतिकान्तं मे मनः शिवसङ्कल्पमस्तु। शुभं भवतु सङ्कल्पः गणानान्दवा गणपतिगुं हवामहे प्रियाणां त्वा प्रियपतिगुं हवामहे निधीनां त्वा निधिपतिगुं हवामहे पशो मम आहमयानि गर्भधमात्वमयासि गर्भधम् अम्बे अम्बिके बालिके नमानयति कशना ससत्वगः सुवरिकाङ्गां पीलवासिनीं मालाम्बोदरं परमसुन्दरमेकदन्तं पीताम्बरं त्रिनयनं परमं पवित्रं मुद्दद्दिवाकरनिभोज्ज्वलकान्तिकान्तं विघ्नेश्वरं सकलविघ्नहरं नमामि। त्वं वैश्वरी शक्तिरनन्तवीरा विश्वस्य वीरं परमाशिमाय सम्मोहितं देव समस्तमेतत् त्वं वै प्रसन्ना भुवि मुक्तिहेतुः। पूर्वस्व श्री गणेशाम्बिकाभ्यां नमः। पाद्योपाद्यमस्तु ध्यानार्थे गन्धाक्षतपुष्पान् समर्पयामि। देवस्य तव सवितो व्रजवे श्रीयोर्बाहुभ्यां पूष्णो हस्ताभ्यां माद्योपाद्यं हस्तोराघ्यं मुखे आचमन्यं सर्वाङ्गे स्नानीयं जलं समर्पयामि। पाञ्चन्य सरस्वतीमपि सरोदसः सरस्वती तु पञ्चदशो देशे भवत्सरिता। पञ्चामृतस्नानं समर्पयामि। भूर्भुवः श्रीगणेशाम्बिकाभ्यां नमः। पञ्चामृतस्नानान्ते शुद्धोदकस्नानं समर्पयामि। शुद्धान् आचमनीयं जलं समर्पयामि। सुजातो ज्योतिका सहस्रमपरोतमा सत्स्वाहा पाशो अग्निर्विश्वरूपगुं संव्यसवद्विभावशो। पूर्वासा श्रीगणेशाम्बिकाभ्यां नमः। वस्त्रोपवस्त्रं यज्ञोपवीतं समर्पयामि। वस्त्रोपवस्त्रान्ते यज्ञोपवीतान्ते आचमनीयं जलं समर्पयामि। सोमो राजा विद्वान् अक्षण्णमी मदन्तः प्रिया अलोकता अस्तोकरस्वभानवो विमलाननिश्चय मतिरो यान्विन्दते हरिः प्रतिमोदध्वं पुष्पवतीः प्रशुभरीः अश्वा इव सजिद्वरिर्विरुधः पारष्णवः काण्डात् काण्डात् परोहन्ते परुषः परुषस्परे एव नो दुर्भे प्रतनुसहस्रेण सतेन च नमो बिल्मिने च कवचिने च नमो पर्मिणे च परोधिने च नमः सुताय च सुतसेनाय च नमो धुन्द्व्याय च हनन्याय च अहिव भोगैः प्रजेति बाहुञ्जाय एतिं परिबाधमानः हस्तनो कृतवां वयुनानि कृतवान् पुमान् पुमान् कोशं परिपात विश्वतः सिन्धोरिव गणासो पातरमियः पतयन्ति रूपाः घृतस्य धारा अरुपो नभाजि काष्ठासेन्दनो बिल्वमानः त्र्यम्बकं जयामहे सुगन्धिं पुष्टिवर्धनं मा उर्वारुकमिव बन्धनं मृत्योर्मुक्षीयमामृतात्। श्रीगणेशाम्बिकाभ्यां नमः। चन्दनानुलेपनं समर्पयामि। चन्दनान्ते यक्षतान् समर्पयामि। यक्षतान्ते पुष्पाणि पुष्पमाल्यां च समर्पयामि। दुर्वाङ्कुरां बिल्वपत्रां च समर्पयामि। नानापरिमलद्रव्याणि सौभाग्यद्रव्यं सिन्दूरं समर्पयामि। सुगन्धिद्रव्यम् अनुलेपयामि। नैवेद्यं पुरतो निधाय धूपदीपौ च दीयावरां मुखमाशिर्बाहुराजन्यः कृतः ऊरु तस्य वैश्यः पद्भ्यां कुशोदरो अजायत। भूर्भुवः श्री गणेशाम्बिकाभ्यां नमः। धूपं आघ्रापयामि, भक्त्या दीपं प्रेक्षामि। देवाय परमात्मने दीपज्योतिर्नमोऽस्तुते। दीपं दर्शयामि। भूर्भुवः श्री गणेशाम्बिकाभ्यां नमः। हस्तं प्रक्षालनं नैवेद्यं नाभ्यायाशीदन्तरिक्षगुंसिष्णोदयोः नमवृतदाभ्यां भूमिदिशः श्रोत्रान्तरान् लोकान् नैवेद्यं नैवेद्यामि। नैवेद्यान्ते ध्यानं ध्यानान्ते आचमनीयं जलं समर्पयामि। अगोंसुनाति अगोंसो प्रियतां परुषा परो गन्धते सोममवतु मदाय रसो अशुभः। श्री गणेशाम्बिकाभ्यां नमः। क्रोधनाथे चन्दनानुलेपनं समर्पयामि। फलेन फलितं सर्वं त्रैलोक्यं सदाचरं तस्मात् फलप्रदानेन पूर्णाः सन्तु मनोरथाः। ऋतुकालोद्भव फलानि समर्पयामि। ताम्बूलं पुङ्गीफलं सदक्षिणाद्रव्यां जलपूरुषेण हरिहा देवायज्ञमदन्वद पशन्तो शाश्वेदार्यङ्गेकमयमः सरथभिः। ताम्बूलं पुङ्गीफलं समर्पयामि। सदक्षिणाद्रव्यं समर्पयामि। प्रदक्षिणामि यानि कानि च पापानि जन्मान्तर्गतानि च तानि सर्वाणि नश्यन्ते प्रदक्षिणां पदे पदे। दक्षिणां निवेदयामि। प्रदक्षिणान्ते प्रार्थयिता। ॐ विघ्नेश्वराय वरदाय सुराप्रियाय लम्बोदराय सकलाय जगद्धिताय नागाननाय प्रियाय विभूषिताय गौरीसुताय गणनाथ नमो नमस्ते। या श्री स्वयं सुकृतिनां भवने सलक्ष्मी पापात्मना कृतधियां हृदये सुबुद्धिं श्रद्धा सदां कुलजनां प्रभवस्य लज्जा तां त्वां नतास्म परिपालय देवि विश्वं। पूर्वासा श्री गणेशाम्बिकाभ्यां नमः। प्रार्थना पूर्वकनन्तकोटि नमस्कारां समर्पयामि। अनेन पूजनेन कृतार्चनेन श्री गणेशाम्बिके प्रीयतां नमः। ॐ नमो भगवते रुद्राय हृदयाय नमः। नमो भगवते रुद्राय वसे स्वाहा। नमो भगवते रुद्राय शिखाय नमः। नमो भगवते रुद्राय हृदयाय नमः। नमो भगवते रुद्राय नेत्राय नमः। ॐ नमो भगवते रुद्राय अस्त्राय नमः। ॐ ध्याये नित्यं महेशं गजगृणभं चारुचन्द्रावतंसं रत्नाकरकोज्ज्वलाङ्गं परमृगनाभीर्यस्तप्रगन्नं सदासेनं सन्दास्मतिर्मगणैर्व्याकृतिं वसानं विश्वाद्धं विश्ववन्दं निखिलभयं पञ्चवक्त्रं त्रिनेत्रं नमः पार्वतीपतये हर हर महादेव। ॐ श्री दुःखरेश्वर साम्ब सदाशिवाय नमः। ध्यानार्थे बिल्वपत्राणि समर्पयामि। ॐ देवस्य तव सवितुः व्रजवेशिनोर्बाहुभ्यां पूर्णो हस्ताभ्यां आद्योपाद्यमस्तूराभ्यं देयात्मन्यं सर्वाङ्गे स्नानीयं जलं समर्पयामि। पायाः पृथिव्यां पयो गदेषु पयो दिव्यान्तरिक्षे पयोधाः पयस्पतिः प्रसिद्धाः सन्तु मयं। श्री दुःखरेश्वर साम्ब सदाशिवाय नमः। पयस्नानं समर्पयामि। पयस्नानान्ते सुदोषस्नानं समर्पयामि। शुद्धोदक्षिणानान्ते आचमनीयं जलं समर्पयामि। दधिग्रावणो अकारे काञ्चनसुर्यपाजिनः सुरभिणो गोगाकर्णायोगेदारिकथा। पूर्वसा श्री दुःखरेश्वर साम्ब सदाशिवाय नमः। दधिस्नानं समर्पयामि। दधिस्नानान्ते शुद्धोदक्षिणानं समर्पयामि। शुद्धोदक्षिणानान्ते आचमनीयं जलं समर्पयामि। घृतं विमिक्षे घृतं धियो निघृते घृतो घृतं घृतं पूर्वासा श्री दुःखरेश्वर साम्ब सदाशिवाय नमः। घृतस्नानान्ते शुद्धोदकस्नानं समर्पयामि। शुद्धाङ्गाचमनीयं जलं समर्पयामि। मधुपादारिदाय ते मधुचरन्ति सिन्धवः मार्वीणाः सन्तो खदिः मधुनतमुतो मधो मधुमत्पार्थिवगोरजः मधुयौरसुनः पिता मधुमानो वनस्पते मधुमासोजः मार्गेर्गावो भवन्तु नः। पूर्वासा श्री दुःखरेश्वर साम्ब सदाशिवाय नमः। मधुस्नानं समर्पयामि। मधुस्नानान्ते शुद्धोदकस्नानं समर्पयामि। शुद्धाक्षाचमनीयं जलं समर्पयामि। अपाकुरदमृतयसगुं सूर्ये सन्तगुं समाहितं मा अपाकुरस्य जोरसम्बोधे। योगिनां तममुपयामयहितो सेन्द्राय स्वादुष्टाङ्गनामे खतेजो निरेन्द्राय स्वादुष्टतमं सदाशिवाय नमः। सर्वस्नानं समर्पयामि। सर्वस्नानान्ते शुद्धोदकस्नानं समर्पयामि। शुद्धाङ्गाचमनीयं जलं समर्पयामि। ॐ च मे सोनिता च मे पयश्च मे रसश्च मे घृतं च मे मधु च मे सखिश्च मे सफेदिश्च मे गृघ्च मे वृणिश्च मे जयन्द्रं च महोदयं च मे जनेन कृपन्तं मां सदाशिवाय नमः। पञ्चामृतस्नानान्ते शुद्धोदकस्नानं समर्पयामि। शुद्धाङ्गाचमनीयं जलं समर्पयामि। अग्गो सुनाति अग्गो सोमयदां परुगा परो गन्धसे सोममवतुमदाय रसो अच्युतः। प्रवर्तनार्थे स्नानं समर्पयामि। भूर्भुवः श्री दुःखरेश्वर साम्ब सदाशिवाय नमः। बिल्वोदकस्नानम्। ॐ मां कपर्दिनो विशल्य बाणवाम् उत अनेशन्नशया इगव आभुर्जनिगन्धुरीनो बिल्विने च कवचिने च नमः पर्विणे च परोदिने च नमः श्रुताय च श्रुतसेनाय च नमः द्वन्द्व्याय च अनन्याय च। साम्ब सदाशिवाय नमः। बिल्वोदकस्नानं समर्पयामि। रायुकञ्जमदग्नेः कश्यपस्य रायुकं देवे रुद्रायुकान्तन्नो असुरायुकं मा। शुद्धोदकस्नानं समर्पयामि। भूर्भुवः श्री दुःखरेश्वर साम्ब सदाशिवाय नमः। शुद्धोदकस्नानं शुद्धबालः सर्वशुद्धबालो मणिबालस आश्विनाः श्वेतः श्वेताक्षोरुणसे रुद्राय पशुपतये कर्णाय मा अवर्ता रुद्रानभो रूपाः पाजन्याः। ॐ भूर्भुवः श्री दुःखरेश्वर साम्ब सदाशिवाय नमः। शुद्धोदकस्नानं समर्पयामि। वस्त्रोपवस्त्रज्ञोपवीतम्। ॐ सुजातो ज्योतिगा धर्मवरोतमा सरस्वः पाशो अग्नेभ्यस्वरूपगुं संव्यवविभावसो। भूर्भुवः श्री दुःखरेश्वर साम्ब सदाशिवाय नमः। वस्त्रोपवस्त्रान्ते यज्ञोपवीतान्ते आचमनीयं जलं समर्पयामि। त्र्यम्बकं जयामहे सुगन्धिं पुष्टिवर्धनं मा उर्वारुकमिव वन्दनं मृत्योर्मुक्षीयमामृतात्। सुगन्धिद्रव्यम् अनुलेपयामि। भूर्भुवः श्री दुःखरेश्वर साम्ब सदाशिवाय नमः। ॐ मात्र्यायुकं जमदग्नेः कश्यपस्य रायुकं मा देवे रुद्रायुकं तन्नो अस्तु त्र्यायुकं मा। भूर्भुवः श्री दुःखरेश्वर साम्ब सदाशिवाय नमः। भस्मानुलेपनं समर्पयामि। तवाङ्गन्धर्व अघना स्वामीन्द्र स्वामी हनुमते स्वामोषधे सोम राजा विमानस्मादमुष्यतो अछन्नमे मदन्तरप्रिया अधोगदा अष्टोघातस्वभानवोत्प्राणविष्ठयामधीजो यान्वेन्द्रते हरिः उपधीः प्रतिमोदर्वं पुष्पवते प्रशुमनेः अश्वाइव चर्वरिर्विरुधा पारष्णवः काण्डात् काण्डात् परोहन्ते परुगः परुगस्वरे देवानो दूर्वे प्रमरुसहस्रेण सदेन जानमं त्रिगुणाकारं त्रिनेत्रं च त्र्यायुधं त्रियणमापशङ्गारं बिल्वपत्रं शिवार्पणम्। ॐ नमः शिवाय। श्री साम्ब सदाशिवाय नमः। ॐ अहिर्बहुलैः प्रजेति बाहुञ्जाया हेतिं परिबाधमानः हसनोऽभ्युवा पयुनानि कृमान् पुमान् पुमान् गुरुं परिपाद विश्वतः। समर्पयामि। भूर्भुवः श्री दुःखरेश्वर साम्ब सदाशिवाय नमः। सिन्दूरं सुवर्णघटं सौभाग्यं सुप्रदनं सुसुखं कामदेवा सिन्दूरं प्रीणीतां। सौभाग्यद्रव्यं सिन्दूरं समर्पयामि। भूर्भुवः श्री पार्वत्यै नमः। उमायै नमः। गौर्यै नमः। शक्त्यै नमः। सिन्दूराभूषणं समर्पयामि। नैवेद्यं वरदो संस्थाप्य धूपदीपं च देया ब्राह्मणोऽसि समुखमाशीर्वाहो राजन्यः कृतः ऊरो अजायत। नैवेद्यं नैवेद्यामि नैवेद्यान्ते ध्यानं ध्यानान्ते याजमनीयं जलं समर्पयामि। अग्गुंसुनादे अग्गुंसो प्रजदां परुघां परो गन्धसे सोमममतुमलाय रसो अच्युतः। भूर्भुवः श्रीदुःखरेश्वर सदाशिवाय नमः। क्रोधनाथे चन्दनं समर्पयामि। इदं फलं मया देवास्थापितं पुरुषस्तवातेन मे सकलावाप्तिर्भवेत् जन्मनि जन्मनि। कालोद्भव फलानि समर्पयामि। ताम्बूलं पुङ्गीफलं सुरक्षिणा द्रव्यं समर्पयामि। भूर्भुवः श्रीदुःखरेश्वर सदाशिवाय नमः। यानि कानि च पापानि जन्मान्तर्गतानि च तानि सर्वाणि नश्यन्ते। प्रदक्षिणां पदे पदे प्रदक्षिणां निवेदयामि। प्रार्थयिता गंगा तरंग रमणीय ललिता गौरी निरन्तरविभूषितवामभागं नारायण प्रियमलङ्कमलापारं वाराणसीपुरपतिं भजतेश्वराधाम्। भूर्भुवः श्रीदुःखरेश्वर साम्ब सदाशिवाय नमः। प्रार्थना पूर्वकरन्तानन्तकोटि नमस्कारान् समर्पयामि। अनेन भूषणेन कृतार्चनेन श्रीदुःखरेश्वर प्रियतां नमः। अभिषेकारम्भः। अभिषेकारम्भः। ओम श्री गणेशाय नमः। श्री वेदपुरुषाय नमः। ओम गणनाथाय हवामहे प्रियाणां त्वा हवामहे निधेनां त्वा हवामहे देवाय। महिमानः सचन्दय पूर्वे साध्याः सन्ति देवाः समृतः पृथिवे च विश्वकर्मणः समृतदाग्रे तस्य तस्य देवत्वमायानपुरे वेदाहमेतं पुरुषं महन्तमादिवर्णन्तमसः परसादातमेव विदधाति नाम्यः वन्दाप्रियदेयनाय प्रजापतिर्देवे अन्तर्जायमानो बहुधा विजायते तस्य योनिं परिपश्यन्ति देवा तस्मिन् हतुर्भुवनानि विद्वा यो देवेभ्यः तपति यो देवानां पुरोहितः पूर्वो यो देवेभ्यो जातो नमो रुचाय ब्रह्मैरुचां ब्रह्मं जनयन्तो देवा अग्रे तद्ब्रुवन्नाय शैवं ब्राह्मणो प्रियातस्य देवा असन्वसे श्रेष्ठते लक्ष्मी जपन्या बहुरात्रे वासेन सदाणि रूपमहिनो जातं माय खण्डिकालां मयि गाणसमलोकं मयि गाणो मा आसो दिशानो बृहवो न भीमो वनागणः शोभणसरिगणेन मा सङ्क्रन्दनो निमितये कवीरः सर्वसेनाय साकमिन्द्रः सङ्क्रन्दनेन निमितेन विष्णुनानुकारेण शबलेन विष्णुनाथेन्द्रेण जयस्वन्वितो नरैवसेन विलासैवसैः सनिगर्गे सगुणोगणेन परिधीयारतेन सोऽहमुपवादमानः प्रभञ्जन्तेनाः प्रविणो युधाजेन स्वाकमेन विचारदानां मा बलविज्ञाय सविरः प्रवीरः सास्वान्वाजी सामानौरः विवीरो अविश्वासो जाये प्रमिन्दरतमादिश गोविदा गोप्रविदं गोविदं प्रवाहं जयन्तमजपविदन्तमोषायजातानवीरत्वमिन्द्रकुञ्जकायो अनुसगौरवदमाविगोत्राणि सहसाकामानोदयो वीरः सतमञ्जुलिङ्गः दशवनः बृहस्पतिनागाणयोस्माकगोसेनावुत्रेशोरिन्द्रः सोमः देवसेनानां विभञ्जतीनां जयन्तीनां मरुतोजं ब्रह्मा इन्द्रशब्दो वरुणस्य राज्ञाद्यानां मरुतां ब्रह्मा महामनसा पुनश्यवानां देवानां यतां प्रसादां हरिकमगमनायुधानुतमनां मामकानां मनाकुसेवृतानां वाजिनां वाजिनां सुरथानां जयतां जन्तुगोपाः अस्माकमिन्द्रः समृते पुरुषे अस्माकं जायवस्था जयन्तु अस्माकं वीरा उत्तरे भवन्तस्मानुदेवा अवतावे कोमेकाञ्चितं प्रतियो भयन्ते ज्ञानाङ्गान्ते परे अग्रे सौकैरन्देनामित्रा समसा सजन्ता मा अवशा परापद सर्वे ब्रह्मसगोंसिते गच्छामि काञ्चनोचिकाः प्रेता जयता नर इन्द्रो वः सर्वशतोग्रावः सन्तु बाहवो नादिव्याजता सदा सोयासेना मरुताः परे कामवेदिनो ओजसा प्रमाणा ताङ्गोहतमसा पवतेन यथामि अन्यो अन्यन्यजनन्नायत्रबाणाः सम्पदन्ति कुमाराभिषिका इव तन्न इन्द्रो बृहस्पतिरतिथिः सर्वशतोभुजाः सर्वशतो मरमाणिते परमणा चालयामि सोमस्वाराजामृतेनानुवसम्मा उरोपर्यो वरुणसे कृणोतु यन्नद्वानुदेवा मदन्तो अम्मा विभ्राण्ड्यपि सोम्यां मध्वायुधमकालपमिरुतम्मा यो अभिरसनाराजाः उपभोगपुरुषाभिराजते उदयञ्जातवेदशां देवं वहन्ति हेतवः दशस्वाय सूर्यं माजेना पावकचषा पुरणयन्तञ्जना उपरोक्तं पर्णमस्य चेतेभ्यः उदयोवागतगोरतेन सूर्यसुजा मध्वायुगुं समञ्जाते संप्रदायं वेन सुतं देवानां मातं प्रगता पूर्वदा विश्वदेवता ज्येष्ठता देवरैवतगुं प्रजनन्दो हसेतुमिमा सञ्जयन्तमुर्या सुरसे अयं वेन चोदन्याचोदजरायुरसोऽभिमाने इममपाकुसङ्गमे सूचसुमग्रामत्वे गृहन्ते चतुरं देवानामुदगादनैकं चक्षोर्मदस्य वरुष्याग्नेः यात्राया वा पृथिवी अन्तरिक्षं सूर्यात्मा जगदुजानैका सविता देव हेतो अभ्यता युवानो सदानो जगति मयिमैवाचलजगदानुदगादपि सूर्या सर्वन्तरिन्द्रते पसे तर्णसुदर्शतो विश्ववासिलोचनं मानसोऽस्य देवतं तन्महित्वं मया कतोमि ततगुं संभरन्ति परमामसे सूर्यमराज्यमहामसे मासे सतोमयमापनसते धादेव महामसे प्रसूर्यसवसा महामसे सुरादेव महामसे मन्नादेवानामुद्राः पुरोहितो विवियोतिरदाभ्यमासायं दैव सूर्यं विवेदिन्द्रजमसदा जनमानवोर्सा प्रतिभागण्यदीतिमाद्या देवा उदिता सूर्यजगमोहसा दुर्जातरव्याता तन्नो मित्रो वरुणो मामहन्तामदितेः सिन्धुः पृथिव्यो वा कृष्णेन रसा प्रमाणो निवेशयन्नमदं मदयच्च हिरण्येन सवितार्थेन देवो जातु गुणानि प्रियं ॐ भो ॐ भुवा ॐ स्वाहा। महाबाहुव्यामुदये नमः या देवशिवातनूरघोरा पापकासिनी नयान सन्वादन्तमया गिरिजन्ता विशाखसे गिरिजन्तासे पुरुषवे शिवाङ्गिरुतनां कुर्माय पुंसे पुरुषं शिवेन वस्सात्वा गिरिशाक्षा वदामसे यथा नः सर्वविजयसंगं सुमना सदा देवोचदेवताधर्मोदेभ्यो विकाहि सर्वाञ्जं भयं सर्वात्र्यासुधान्योधराचे परासुभासविसाम्रो अर्गुरो सुमङ्गलः ये चैन गौरुद्राविदोदृष्टाः सतो वैकाग्निवीमहे असयो गणपतिनीलग्रीवो विलोहिता उदैनं गोपालशरणमुदाजासुमृयादिनः नमोऽस्तु नीलग्रीवाय सहस्राक्षाय मीडुके अथो ये सुगारोहन्तेभ्यो करन्नमः प्रमोचरन्मनसुमयोराद्योऽयं मायाशदेहसैकवापराधा भगवो ममाभियन्ननो कमलिनो विशल्यो बाणवामुदाने सन्नशयानिकवापुरुषनिकान्तले जाते धर्मेषु समास्ते बभूवते धनो दयात्मन् परिभुजा परिदे धन्मनो हेतुस्मान् विडक्तु विश्वासतो दैवालेस्मान् देहितं मा अवतरं शिवो नः सुमना भवान् मनसायुधायाना सदाय सुमने भाव्यामुदते नमो भाव्यान्तव धर्मने मानो महन्तमुदमानो रगं मानव शन्तमुदमानो गिरं मानोपदे मिदरं मोदमातरं मानः प्रियासन्वोदरीका मानस्तोके तनये मान आयुभिमानो गोपमानो स्वे कुरेरिका मानो वीरात्रभाविनोपदे मन्दासन्वावामहे नमो हिरण्यवाहवे सेनाने शान्तपदये नमो नमो वृषभ्यो हरिकेशभ्यः पुरोणामुदये नमो नमः सकेन्द्राय देवदेवदेनां पदये नमो नमो हरिकेशाय पवित्रे पुषाणां पदये नमो नमो पुरुषाय व्याधिनेनानां पदये नमो नमो भवसेत्य जगदां पदये नमो नमो रुद्राय तायिने क्षेत्राणां पदये नमो नमः सूताय अन्यगणानां पदये नमो नमो रोहिताय तपदे विषाणां पदये नमो नमो भुवन्तये वासिताय पदीनां पदये नमो नमो मन्त्रिणे वाणिजाय विषाणां पदये नमो नमो चैर्गोकाय ग्रन्थ्यदेवतीनां पदये नमो नमः कृष्णाय धावते स्मरां पदये नमो नमः सहमानाय व्याधिनां पदये नमो नमो निघण्टे कपुवाय सेनानां पदये नमो नमो निशेरवे परिचराय अरण्यानां पदये नमो नमो पञ्चरे परिपञ्चरे स्थायूनां पदये नमो नमो निघण्टे तदराणां पदये नमो नमः शिखाय व्योजिकाय विलोकनां पदये नमो नमो शिवयोनकञ्चलोकयन्तानां पदये नमो नमो ग्रे कृष्णाय कुलुञ्चानां पदये नमो नमः शिवो नमो नमः धन्वानेभ्यः प्रजाने विशवो नमो नमः शिवो नमो नमो विजयो नमो नमः सुदेवो नमो नमः सेनानेभ्यः सेनेभ्यः नमो नमः विशो नमो नमः स्वाभ्यः स्वापतिविशवो नमो नमो सेभ्यः सपतिविशवो नमो नमः व्याधिनेभ्यो देवशवो नमो नमो देवशवो नमो नमो गणेभ्यो गणपतिविशवो नमो नमो भ्रातृभ्यो भ्रातृपतिविशवो नमो नमो विशेभ्यो विशपतिविशवो नमो नमो विरूपेभ्यो विरूपेभ्यो नमो नमः सेनाभ्यः सेनाभिषवो नमो नमो रतियो नमो नमः श्रीभ्यः सङ्ग्रहितविशवो नमो नमो माभ्यो रतिविशवो नमः रतियोदकारेभ्यो नमो नमः विलालेभ्यः कर्मालेभ्यो नमो नमो निकालेभ्यः पुण्येभ्यो नमो नमः सुर्यो मृगविशवो नमो नमः सुभ्यः सुपतिविशवो नमो नमो भवाय कुलाय नमः सर्वाय पुष्पदे च नमो नीलग्रीवाय श्रीगण्ठाय नागभजने सुरेशाय नमः सहस्राक्षाय सन्मने च नमो गिरिजाय दुष्टाय च नमो मीक्षमाय च कुमते च नमो स्वाय वामनाय च नमो वेदे च वैरीयसे च नमो वृताय च वृते च नमो व्याय च वृताय च नमः स्वेच्छाय च नमः शीघ्राय च श्रेयाय च नमो रुम्याय च अवसरण्याय च नमो नादेयाय च दिव्याय च नमो देशाय च गणेशाय च नमः पूर्वजाय च अपरजाय च नमो देवाय च अपरजाय च नमो जगन्याय च पुण्याय च नमः सोम्याय च पुण्याय च नमो याम्याय च क्षेम्याय च नमः सोम्याय च अवसरण्याय च नमो प्रजाय च कल्याय च नमो वन्याय च कृष्याय च नमः सर्वाय च पशुवाय च नमः सुरेराय च सुरदाय च नमः शूराय च वेदिने च नमो बिल्विने च कवचिने च नमो परमिने च परोदिने च नमः सुराय च सेनाय च नमो तुल्याय च हरण्याय च नमो धरे च युगाय च नमो निघण्टे च पुनमदे च नमः सेने कवेदाय च नमः स्वायुधाय च धर्मणे च नमः सूर्याय च प्रियाय च नमः काट्याय च लिंगाय च नमः कुल्याय च कव्याय च नमो नादेयाय च वैष्णवाय च नमः रूप्याय च प्रियाय च नमो वीराय च प्रियाय च नमो वैद्याय च नित्याय च नमो वाक्याय च वाक्याय च नमो वाचाय च हेम्याय च नमो वास्तुवाय च वास्तुवाय च नमः सोमाय च नमः सदाय च अरुणाय च नमः शङ्करे च बुधुदय च नमो ग्राय च भीमाय च नमो ग्रेवधाय च दूरेवधाय च नमो अन्तेश हरियसे च नमो वृषभ्यो हरिकेशभ्यो नमस्ताय नमः संभवाय च मयोभवाय च नमः शङ्कराय च महेश्वराय च नमः शिवाय शिवराय च नमः महाराजाय च राजाय च नमः प्रकरणाय चोत्तरणाय च मधीराय च। मनसमे दिनेन कल्पान्तां मा ओजसमे सात्मात्मा तमे तमुत्तमे सर्मतमे वर्मतमेऽङ्गानि तमे श्रीनि तमे परोमि तमे शरीराणि तमे आयुष्यमे जराचमे दिनेन कल्पान्तां मा यश्चन्तमादिवयन्तमे मनुषमे भानुषमे मृतमे रतमे देवाचमे महिमाचमे परिमाचमे प्रतिमाचमे परिमाचमे द्रागिमाचमे वृद्धञ्चमे वृद्धचमे दिनेन कल्पान्तां मा श्रियञ्चमे सदाचमे जगचमे धनञ्चमे विसञ्चमे माचमे क्रीडाचमे मोदचमे जातञ्चमे दर्गमाणञ्चमे सुक्तञ्चमे सुखितञ्चमे दिनेन कल्पान्तां मा ऋतञ्चमे व्रतञ्चमे धनञ्चमे नामयचमे जीवाचमे दीर्घायुषञ्चमे नमलञ्चमे भयञ्चमे सुखञ्चमे शयनञ्चमे सुखाचमे सुदिनञ्चमे दिनेन कल्पान्तां मा जन्ताचमे गताचमे क्षेमचमे वृद्धमे सुखञ्चमे माचमे संविदमे ज्ञातञ्चमे सूचमे वसूचमे श्रीरञ्चमे लयचमे दिनेन कल्पान्तां मा सञ्चमे मयसमे प्रियञ्चमे कामचमे कामचमे सौमनसमे फलचमे द्रविणञ्चमे फलञ्चमे प्रेयसमे वसीयसमे तसमे दिनेन कल्पान्तां मा उच्चमे सूर्यराजमे वयसमे रसमे गृधञ्चमे मधुचमे सकृचमे सवेचमे कृतमे मृदमे नेत्रञ्चमे हृदयञ्चमे दिनेन कल्पान्तां मा कृष्णमे राजसमे प्रपञ्चमे प्रभुजमे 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 पूर्णञ्चमे पूर्णधनञ्चमे प्रेमञ्चमे चन्दमे नञ्चमे चमे दिनेन कल्पान्तां मा पितञ्चमे वेद्यञ्चमे भूतञ्चमे भविष्यमे सुगञ्चमे सुगञ्चमे वर्धञ्चमे कृतञ्चमे कृतजमे मदितमे सुगञ्चमे दिनेन कल्पान्तां मा प्रियसमे जवाचमे माकाचमे दिलाचमे मृगाचमे कल्पाचमे प्रियङ्गवचमे णवचमे रामाकाचमे लीलाचमे गोदेवमाचमे मधुराचमे दिनेन कल्पान्तां मा अस्माचमे मृतिकाचमे गिरेचमे पर्वताचमे सिगताचमे वनस्पतिचमे हिरण्यचमे तमे सामञ्चमे रोहञ्चमे श्रीसञ्चमे द्रभुजमे दिनेन कल्पान्तां मा अग्नितमयावसमे वेदसमावगदेशमे गणपत्याचमे गणपत्याचमे ग्राम्याचमे बुधवारण्याचमे वृतञ्चमे ऋतमे भूतञ्चमे भूतिषमे दिनेन कल्पान्तां मा वसुजमे भगदितमे कर्मचमे कृतिषमे तसमे मुसमे गदिष्यमे दिनेन कल्पान्तां मा अग्निष्टमे अग्निषमे कृतमे सोमसमे कृतमे सविताचमे सरस्वतीचमे कृतमे पूर्वाचमे कृतमे बृहस्पतिचमे कृतमे दिनेन कल्पान्तां मा कृतमे कृतमे वरुणचमे कृतमे धाताचमे कृतमे तुषाचमे कृतमे मंगलचमे कृतमे ध्रुवेचमे देवाय कृतमे दिनेन कल्पान्तां मा मित्रश्चम पृथिवीचमे चमे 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 द्योचमे चमे समाचमे चमे चन्द्राणिचमे चमे रजसमे चमे दिनेन कल्पान्तां मा अग्निसमे रमसमे धावितमे दिवञ्जमापजमे प्रजामसमे द्रवायवसमे भैरावरुणसमे विनसमे बद्रनामसमे इंद्रजमे वन्देतमे दिनेन कल्पान्तां मा आग्रहणसमे वैश्वदेवसमे लोकसमे वैश्वानरसमे ग्रहणसमे महावैश्वदेवसमे मधुदीयासमे निकेवलसमे नामसमे सार्वसमे मात्मीपकसमे हारियोजनसमे दिनेन कल्पान्तां मा रसमे तमसासमे वायव्यानितमे द्रोणकलसमे ग्रावाणसमे अधिकवणेतमे पूतकृतमाधवनीयसमे वेदसमे भयसमे भगदसमे भगाकारसमे दिनेन कल्पान्तां मा हरिसमे धामसमे धमे सूर्यसमे प्राणसमे समे रसमे पृथिवीसमे दिशमे दिशमे द्यौसमे कुलयादुलयोदशमे दिनेन कल्पान्तां मा रतञ्जमनिलवसमे रसमे संवत्सरसमे होरात्रे उर्वशे बृहस्पतिसमे दिनेन कल्पान्तां मा एकादशमे दशमे दशमे पञ्चमे पंचमे सप्तमे सप्तमे नवमे नवमे एकादशमे एकादशमे त्रयोदशमे त्रयोदशमे पंचदशमे पंचदशमे सप्तदशमे सप्तदशमे नवदशमे नवदशमे एकविंशतिशमे एकविंशतिशमे त्रयोविंशतिशमे त्रयोविंशतिशमे पंचविंशतिशमे पंचविंशतिशमे सप्तविंशतिशमे सप्तविंशतिशमे नवविंशतिशमे नवविंशतिशमे एकविंशतिशमे एकविंशतिशमे त्रयोविंशतिशमे दिनेन कल्पान्तां मा चतुर्दशमे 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 द्वादशमे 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 षोडशमे षोडशमे विंशतिशमे विंशतिशमे चतुर्विंशतिशमे चतुर्विंशतिशमे षड्विंशतिशमे षड्विंशतिशमे द्वात्रिंशतिशमे द्वात्रिंशतिशमे एकत्रिंशतिशमे एकत्रिंशतिशमे चत्वारिंशतिशमे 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 दिनेन कल्पान्तां मा त्रिविंशमे त्रिविंशमे त्रिवांशमे त्रयोविंशमे पञ्चाविंशमे पञ्चाविंशमे त्रिविंशमे त्रिविंशतिशमे त्रिवांशमे त्रयोविंशमे दिनेन कल्पान्तां मा पटवांशमे पटोविंशमे सातमे वदातपरिकंशमे वेनशमे नमोष्टमे देवशमे दिनेन कल्पान्तां मा पादाय स्वाहा प्रजाय स्वाहा विराय स्वाहा कृतवे स्वाहा कृते स्वाहा मुदय स्वाहा युगाय स्वाहा मुदाय वै नमोंसिनाय स्वाहा विनमोंसिनाध्याय स्वाहा ध्याय भौमनाय स्वाहा मूलदेवते स्वाहा अधिपतये स्वाहा प्रजापतये स्वाहा यन्तेनामुदाय दोन्तार्जमनोर्जे स्वाहा प्रजानां मातृकाय आग्नेय कपदां प्राणोजनेन कपदां मुजनेन कपदां समुद्रनेन कपदां मारुतेन कपदां मनोजनेन। कृपदामात्मा कृपदाम ब्रह्माजने कृपदाम योदने कृपदाम विसुदने कृपदाम निकंदने कृपदाम विनोदने कृपदाम मस्तो स्वदेवागणमामृता ओम प्रजापते प्रजाभूमे स्वाहा। कुमारिचं प्रभृते मनोजतो प्रभृते साम्बराणां प्रभृते श्रोत्रं प्रभृते बाहुजां सार्णो भवतु भुवनस्य पते भूर्भुवः स्वाहा। विष्णुर्नमः नन्नो बाधः पुदान्तन्नतपसुर्जः सन्नः कृतदेवः प्रजन्यो परिगतुवानिकं भवन्तुनः षड्भुं रात्रिः वदधीयतां सन्नैन्द्राग्नि भवदामो भेः सन्नैन्द्रा वरुणारासव्या सन्नैन्द्रा भूखणापादसातो समेरा सोमा सुमिताय सञ्जो नो देवी दर्शया भवन्तु वेदये सञ्जोर्वन्तुनः शिवना प्रवीणो भवानि चलानिवेशने चानः सर्वप्रदाः अपोषामयो भुवः नामये यो वाशिवतमोरसस्तस्य भाजयते अनावसरीमातरः समारङ्गमावो शिक्षयाय निर्मलाय मोदने धारणः यो शान्तिरन्तरे ओम शान्तिः पृथिवी शान्तिरापः शान्तिरोगदयः शान्तिः मनुमलयः शान्तिर्वे देवाः शान्तिर्मदान्तिः सर्वगुण शान्तिः शान्तिरेव शान्तिः सामा शान्तिरे सर्वाणि भूतानि समीक्षान्तां मित्रस्य तत्सुखा सर्वाणि भूतानि समीक्षे मित्रस्य तत्सुखा समीक्षा महेन्द्र तत्सुखमाजोक्ते संसृजीव्या संयोक्ते संसृजीव्या सम्मा नमस्ते हरसे सूचिके नमस्ते यद्वर्तिके नमस्ते सुखमन्नुहेदयः मामुकोशमंसिको भवान् नमस्ते सुविदुते नमस्ते तनवे नमस्ते भगवान् वसुतः स्वाहा समीयते ततो यतः समीयते ततो नो वयं पुरुषन्नाभ्यो वयं नासुभ्यः सुद्रियाणां सन्तु सर्वे सन्तु सन्तु वयं महातृते वयं पुरुषार्थं देवता चंद्रमा देवता वसवो देवता दुरा देवता क्रिया देवता मरुतो देवता शिवे देवा देवता देवतेन्द्रो देवता वरुणो देवता। ओम सद्यो जातं प्रपद्यामि सद्यो जाताय वै नमो नमः। भवे भवे नादवरे भवस्मात् भवोद्भवाय नमः। भवदेवाय नमो ज्येष्ठाय नमः श्रेष्ठाय नमः श्रेष्ठाय नमो रुद्राय नमः कालाय नमः विकरणाय नमो बलाय नमो बलप्रमदनाय सर्वभूतदमनाय मनोज्ञाय नमः। अगुरेभ्यो भवेभ्यो घोरघोरतरेभ्यः सर्वेभ्यः सर्वधर्मेभ्यो नमस्ते सर्वरूपेभ्यः तत्पुरुषाय विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ईशानः सर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्मादिउदयं मनोदिउदयं मामिस्मि अस्तु तदा शिवो मा शिवो नाम शिवस्ते पिता नमस्ते अस्तु मामाहि निवर्तयाम्यायुगे नार्याय वरजनाय शोकाय सुनराय सुवीर्याय विश्वानि देव समितुर्वेदानि वासुवाय वरन्तन्न आशुवाद्यो शान्तिरन्तरिक्षगुं शान्तिः पृथिवी शान्तिरापः शान्तिरोगदयः शान्तिः वनस्पतयः शान्तिर्विश्वे देवाः शान्तिर्ब्रह्म शान्तिः सर्वगुं शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि। ॐ सर्वे ओम नमः शिवाय। सर्वं देवा प्रसीद शिवशङ्करा। ओम मयिनो श्री रुद्राभिषेक कर्मणः श्री भवानी शंकर महारुद्रदेवताः प्रीयन्तान् नमः। नमो भगवते रुद्राय हृदयाय नमः। नमो भगवते रुद्राय सुते स्वाहा। नमो भगवते रुद्राय शिखाय रुद्राय। नमो भगवते रुद्राय कवचाय होम। नमो भगवते रुद्राय नेत्राय रुद्राय। नमो भगवते रुद्राय अस्त्राय परा। ध्याये नित्यं मयि समनतिग्रहं चारुचन्द्रावसंसरत्नाकर्गोचराङ्गं पुरुषयां प्रहन्नं मुदमासीनं सुमन्तास्तुतर्मणे व्याघ्रकृतिं प्रधानं विश्वान्तं विश्वन्तं निग्रहं पञ्चवक्त्रं त्रिनेत्रं। ॐ नमः शिवाय। रुद्राय तपसे कपर्दिने छायवीराय प्रभनामहे मतिः जाता समासविपदे चातुकपदे विषमाङ्गुष्ठाङ्ग्रामे अस्मिन् नानातुराम सदा शिवाय नमः। उत्तरपूजनार्थे सर्वोपचारार्थे गन्धाक्षरपुष्पाणि समर्पयामि। नमस्करोमि। दुःखेश्वर साम्ब सदा शिवाय नमः। आरातिक्यं प्रज्वाल्य। ॐ जले ज्वाला तले ज्वाला ज्वाला पर्वतमस्तके त्रैलोक्यव्यापनी ज्वाला ज्वाला देवी नमोऽस्ते। ॐ ॐ जय शिव ओंकार मन भज शिव ओंकार ब्रह्मा विष्णु सदा शिव बोले भोलेनाथ महाशिव हर धांगे धारा। ओम हर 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 महादेव कानन चतुरानन पंचानन राजे शिव पंचानन राजे हंसासन गरुड़ासन हंसासन गरुड़ासन भिजवाहन राजे। ओम हर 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 महादेव जय भुज चार चतुर्भुज दस भुज सोहे शिव दस भुज सोहे तीनों रूप निरखता शिव जी का रूप निरखता त्रिभुवन जन मोहे। ओम हर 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 महादेव अक्षमाला वनमाला रुंडमाला धारे शिव रुंडमाला धारे चंदन मृगमद चंदा केसर मृगमद रेफल भारे शुभकारी। ओम हर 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 महादेव श्रीकांबर पीतांबर भागांबर अंगे शिव भागांबर अंगे सनकादिक प्रभुतादिक इंद्रादिक ब्रह्मादिक भूतादिक संगे। ओम हर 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 महादेव करमाधे सुखमंडल चक्र सुलधरता शिव रुद्र सुलधरता जग करता जग हरता सुख करता दुख हरता जग पालन करता। ओम हर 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 महादेव ब्रह्मा विष्णु सदा शिव जानत अविवेका शिव जानत अविवेका प्रणवाक्षर के महादेव ओंकारेश्वर महादेव ये तीनों एका। ओम हर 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 महादेव काशी में विश्वनाथ विराजत नंदो ब्रह्मचारी शिव भोले भंडारी नच उठ भोग लगावत शिव जी के दर्शन पावत महिमा अति न्यारी। ओम हर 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 महादेव त्रिगुणा स्वामी जी की आरती जो कोई नर गावे शिव प्रेम सहित गावे गात शिवानंद स्वामी भजत हरि हर स्वामी वांछित फल पावे। ओम हर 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 महादेव कर्पूर गौरं करुणावतारं संसार सारं भुजगेन्द्रहारं सदा वसन्तं हृदयारविन्दे भवां भवानी सहितां नमामि। आरातिक्यं नीराजनं समर्पयामि। जलेन शीतलीकरणं पुष्पैः देवताय वन्दनम् आरातिग्रहणं हस्तप्रक्षालनं मन्त्रपुष्पाञ्जलिः यज्ञेन यज्ञमय ग्रन्थदेवास्तानि धर्माणि प्रथमान्याधन्ना देहनाकं महिमानः सचन्द्रपूर्वे शाक्याः शान्तिदेवाः। नानासुगन्धिपुष्पाणि यथाकालं भवानि च पुष्पाञ्जलिर्मया दत्ता गृहाणा शिवशङ्कर गृहाणदुःखरेश्वरः। ॐ अनेन कृतार्चनेन। शिवः प्रियतां नमः। ॐ दीर्घायुस्तौ दीर्घनिकायस्मै चत्वाघानाम्यहम् अतो तवान् दीर्घायुर्भूत्वा सतबलसाभिरोहतात्। ॐ मन्त्रार्था सकला सन्तु पूर्णा सन्तु मनोरथा शत्रूणां बुद्धिनाशस्तु मित्राणामुदयस्तव। सर्वे यजमानस्य सकलमनोरथसिद्धिरस्तु उत्तरोत्तरवृद्धिरस्तु। श्री विश्वेश्वरशरणो श्री दुःखरीश्वर करोस्तु। नमः पार्वती पते हर हर महादेव। नमः सर्वहितार्थाय जगदाधारे साष्टाङ्गोय प्रणामस्ते प्रयत्नेन मया कृता अन्यथा शरणं नास्ति त्वमेव शरणं मम। तस्मात् कारुण्यभावेन रक्ष रक्ष शिवशङ्कर। पापोऽहं पापकर्माहं पापात्मा पापसंभवः त्राहि मां पार्वतीनाथ सर्वपापहरो हरः। वैदिक ऊर्जा के माध्यम से आज का रुद्राभिषेक का कार्यक्रम संपन्न हुआ। नमः पार्वती पते हर हर महादेव।